Welcome to EPG पाठशाला. EPG पाठशालायां भवतां समेषां हार्दं स्वागतं व्याहरामि. अहं BV वेङ्कटरमणः कर्नाटकसंस्कृतविश्वविद्यालये सहाचार्यपदे कार्यं कुर्वाणः अद्य लघुमञ्जूषाग्रन्थे शब्दस्य प्रामाण्यव्यवस्थापनम् इति शीर्षकम् अधिकृत्य किंचित् पाठयितुं भवतां पुरतः उपस्थितोऽस्मि. प्रिय छात्राः, लघुमञ्जूषा ग्रन्थे विद्यमानं शक्तिप्रकरणम् अधिकृत्य एतावता 5 पाठाः जाताः, भवद्भिः श्रुताश्च. तत्र संकेतग्रहप्रक्रियाख्यशीर्षकः चतुर्थः पाठः एकं विषयम् अवलम्ब्य न प्रवृत्तः, अपितु प्रासंगिकान् विषयान् बहून् अवलम्ब्य आसीदिति भवद्भिः ज्ञातमेव. तद्वत् शब्दार्थसम्बन्धे पक्षत्रयम् इति शीर्षकः पञ्चमः पाठोऽपि प्रायशः तत्समकक्षः आसीत् इत्यपि भवद्भिः ज्ञातमेव. यतोहि सोऽपि पाठः प्रासंगिकविचारपूर्ण एव आसीत्. मुख्यांशसम्बद्धविषयस्तु एक एव, अन्ये सर्वेऽपि प्रासंगिका आसन्. किन्तु इदानीं पाठ्यमानः षष्ठः पाठः यः वर्तते तद्वत् पूर्वोक्तपाठवत् अनेकान् प्रासंगिकविचारानेव अवलम्ब्य नास्ति, अपितु एकमेव विषयमवलम्ब्य प्रवर्तते. शब्दस्य प्रामाण्यम् इति एकं विषयमवलम्ब्य एव प्रवर्तते. तस्मात् छात्राणां पाठस्यास्य ग्रहणे क्लेशो न स्यादिति विश्वसिमि. यद्यपि पाठोऽयम् एकमेव विषयमवलम्ब्य प्रवर्तते, तथापि शक्तिप्रकरणस्य शब्दस्य प्रामाण्यव्यवस्थापनस्य च का संगतिः इति प्रश्नस्तु बाधते एव. तत्र तु प्रासंगिकी संगतिरित्येव समाधानं. तत् कथम् इति पाठस्य पाठनकाले द्रक्ष्यामः. पाठस्य अस्य शीर्षकं तु स्पष्टं संशयमुक्तं च वर्तते. शब्दस्य प्रामाण्यसमर्थनम् इति शीर्षकेण शब्दः प्रमाणं न वा इति विचारबोधनमेव अस्य पाठस्य मुख्यमुद्देश्यम् इति ज्ञातुं शक्यते. किन्तु शक्तिप्रकरणे शब्दस्य प्रामाण्यसमर्थनस्य कः सम्बन्धः, का च संगतिः, का वा आवश्यकता, कुतः अयं विचारोऽत्रानीतो नागेशेन इति संशयः छात्रान् बाधते एव. अपि च केन शब्दप्रामाण्यं तिरस्कृतं, येन तत्समर्थनमिदानीं कर्तव्यमापतितम् इत्यपि संशयो जागर्त्येव. शब्दस्य प्रामाण्यं निरसनीयं वा भवतु उत समर्थनीयं वा भवतु, प्रथमतः प्रमाणं नाम किमिति अज्ञात्वा किमर्थं शब्दविषये प्रामाण्यसंशयो जायते इति निरूपयितुमपि न शक्यते. अतः शब्दप्रामाण्यव्यवस्थापनमिति शीर्षकस्य अस्य पाठस्य शब्दप्रामाण्यप्रदर्शन अन्तर्गततया शक्तिप्रकरणस्य अस्य च शीर्षकस्य संगतिप्रदर्शनं, प्रमाणसामान्यलक्षणनिरूपणं, केन शब्दप्रामाण्यं तिरस्क्रियते तत्र च को हेतुरित्यादि प्रदर्शनम्, अन्ततो गत्वा नागेशेन कथं प्रामाण्यं समर्थ्यते इति बोधनं चास्य पाठस्य मुख्यानि उद्देश्यानि. प्रियछात्राः, इदानीमेव उक्तरीत्या छात्राणाम् अयं संशयो भवति यत् शब्दस्य प्रामाण्यं भवतु मा वा भवतु, किन्तु शक्तिप्रकरणे मुख्यतया प्रवर्तमाने सति तत्र असंबद्धस्य शब्दप्रामाण्यसमर्थनस्य का संगतिः, किमर्थमिदमत्र बोधनीयम् इति. अतः सर्वप्रथमं संगतिं पश्यामः.
విగతాన్ పంచపాఠాన్ శ్రుతవతశ్ఛాత్రాః అవశ్యం జానంతి యత్ నాగేశేన ఏతావత్సు పాఠేషు బహుధా ప్రయాసేన శబ్దార్థయోః తాదాత్మ్యం వ్యవస్థాపితవాన్ ఇతి. తచ్చ తాదాత్మ్యం వాస్తవ అభేదఘటితం ఇత్యపి తేన విగతేషు పాఠేషు ఏకత్ర నిరూపితం. ఏవం సతి శబ్దార్థయోః అభేదాత్ సమవ్యాప్తతా పర్యవసన్నా. यदि शब्दार्थयोः तादात्म्यं स्वीक्रियते तर्हि शब्दार्थयोरभेदात् समव्याप्तता पर्यवसन्ना. तथा सति वैशेषिकः शङ्कते शब्दस्य प्रामाण्यं भज्येत इति. यदि शब्दार्थयोः समव्याप्तता पर्यवस्येत तर्हि वैशेषिकस्य अयं प्रश्नः शब्दस्य प्रामाण्यं भज्येत इति. अतः शब्दस्य प्रामाण्यं समर्थनीयम् आपतितमिति शक्तिप्रकरणे प्रवर्तमाने शब्दप्रामाण्यसमर्थनस्य प्रासङ्गिकी संगतिः वर्तते. पुनः अयं संशयो भवत्येव, वैशेषिकेन तथा आशङ्काकरणे बीजं वा किम्? यतोहि शब्दार्थयोः तादात्म्यस्वीकारमात्रेण किमर्थं शब्दस्य प्रामाण्यभङ्गशङ्का कर्तव्या इति चेत् शब्दार्थयोः तादात्म्ये सति समव्याप्तता स्यात्. समव्याप्तता नाम स्वव्यापकत्वे सति स्वव्याप्यत्वं. स्वव्यापकत्व स्वव्याप्यत्व उभयं यदि भवति चेत् तदा समव्याप्तता इत्युच्यते. यथा वह्निमान् धूमात् इत्यनुमाने धूमो न समव्याप्तः, यतोहि तत्र धूमे वह्निव्याप्यत्वं तु वर्तते, किन्तु वह्निव्यापकत्वं नास्ति. वह्नेरेव धूमव्यापकत्वात्. अतः सः विषमव्याप्तः इत्युच्यते. तमो न वायुः सदा गतिमत्वाभावादित्यनुमाने तु सदा गतिमत्वाभावरूपहेतुस्तु समव्याप्तः इत्युच्यते. तत्र हेतौ साध्यभूत वायुभेद निरूपितं व्याप्यत्वमस्ति, वायुभेदनिरूपितं व्यापकत्वञ्चापि वर्तते इति सदा गतिमत्वाभावरूपहेतुः समव्याप्तः इत्युच्यते. एवञ्च प्रकृतेपि शब्दार्थयोः तादात्म्ये सति शब्दे अर्थस्य व्याप्यत्व व्यापकत्व उभयं वर्तते. अतः शब्दः अर्थस्य समव्याप्यः इति शब्दस्य प्रामाण्यं न स्यात् इति वैशेषिकेन आशङ्कितायां शब्दप्रामाण्यं समर्थनीयमिति पाठस्य अस्य आरम्भे संगतिः भवितुमर्हति. प्रियछात्राः, अहम् अवश्यम् इदानीं जानामि यत् भवतः सर्वान् कः संशयो बाधमानोऽस्ति इति. वैशेषिकेन शब्दप्रामाण्य आशंका क्रियतान्नाम, किन्तु तेन तथा शंकाकरणे प्रदर्शितो हेतुस्तु शब्दार्थयोः तादात्म्ये सति समव्याप्तता स्यात्, अतः शब्दस्य प्रामाण्यं भज्येत इति. अत्र अस्माकं संशयो भवति, समव्याप्यत्वं भवतु तावता शब्दस्य प्रामाण्यं कुतो भज्यते इति. अतः प्रथमतः प्रमाणविषये तेषां का प्रक्रिया इति सम्यक् अवगन्तव्या. तथा सति तेषां प्रश्नस्य आशयः कः इति ज्ञातुं शक्यते. तेषां प्रक्रिया तु इत्थं वर्तते. प्रमाकरणं हि प्रमाणम् इत्युच्यते. एवञ्च चक्षुषा घटप्रत्यक्षे जाते तत्र जायमानां प्रत्यक्षप्रमां प्रति करणीभूतस्य इन्द्रियस्य प्रत्यक्षं प्रति प्रमाणत्वं सिद्ध्यति. एवमेव धूमं दृष्ट्वा वह्नेः अनुमितौ जातायां तत्र जायमानाम् अनुमितिं प्रति करणीभूतस्य परामृश्यमानलिङ्गस्य अनुमानत्वम् अर्थात् अनुमितिं प्रति प्रमाणत्वं सिद्ध्यति. एवमेव गोसदृशो गवय इति जायमानाम् उपमितिं प्रति करणीभूतस्य सादृश्यज्ञानस्य
उपमानत्वम अर्थात उपमितिं प्रति प्रमाणत्वं सिद्ध्यति। एवमेव शब्दाज्जायमान अर्थोपस्थितिं प्रति शाब्दबोधं प्रति च करणीभूतस्य शब्दस्य शाब्दं प्रति प्रमाणत्वम् इति नैयायिकानां सिद्धान्तः। किन्तु वैशेषिकाः चत्वारि प्रमाणानि नाङ्गीकुर्वन्ति, अपि तु प्रत्यक्षं प्रति प्रमाणभूतमिन्द्रियमेकं प्रमाणम्, अनुमितिं प्रति प्रमाणभूतम् अनुमानञ्च एकं प्रमाणम् इति आहत्य द्वे एव प्रमाणे वैशेषिकाः मन्यन्ते। यतो हि उपमानशब्दयोरपि अनुमाने एव अन्तर्भावात्, अतः शब्दस्य प्रामाण्यं नास्तीति वदतां वैशेषिकानां सर्वदा प्रामाण्यं नास्तीत्यभिप्रायः इति न मन्तव्यं। किन्तु तस्य अनुमाने एव अन्तर्भावात् पृथक् प्रामाण्यं नास्ति इति वैशेषिकानाम् आशयः। यथा वह्निमान् धूमात् इति स्थले धूमः वह्निव्याप्यः इति व्याप्यत्वादेव वह्निरूपसाध्यज्ञानं जनयति, अन्यथा तु न। तस्मादेव परामृश्यमानधूमः अनुमानप्रमाणम् इत्युच्यते। तद्वत् अयं गवयपदवाच्यः गोसादृश्यात् इति गोसादृश्यं हेतूकृत्य गवयपदवाच्यत्वज्ञानं जायते इति गवयपदविषयिणी या उपमितिरस्ति सा च इदानीमुक्तरीत्या परामृश्यमानात् गोसादृश्यरूपा लिङ्गाज्जायते इति तस्या अनुमितावेव अन्तर्भावः। एवञ्च गोसादृश्यज्ञानस्यापि अनुमितिं प्रत्येव करणत्वात् गोसादृश्यस्यापि अनुमानत्वमेव न तु पृथक् प्रमाणत्वम्। एवं रीत्या यथा उपमानस्य अनुमाने एव अन्तर्भावः, तथा शब्दस्यापि अनुमाने अन्तर्भावः सिद्ध्यति। यतो हि शब्दस्य अर्थोपस्थितिं प्रति करणत्वात् शब्दः शाब्दं प्रति प्रमाणमिति व्यवहारः। किन्तु शब्दार्थयोः तादात्म्येन अभेदात् शब्दस्य अर्थसमव्याप्तता वर्तते इति एतावता वर्णितम्। एवञ्च व्याप्यत्वाद् यथा धूमो वह्निमनुमापयति तथा व्याप्यत्वादेव शब्दः अर्थमनुमापयति इति शब्द अर्थानुमितिं प्रत्येव करणं न तु शाब्दं प्रति इति अनुमितिं प्रति करणत्वात् शब्दस्याप्यनुमानत्वमेव न तु पृथक् प्रमाणत्वम् इति वैशेषिकानाम् आशयः एवं रीत्या ज्ञातव्यः। तथा च अनुमानप्रयोगः तेषां वर्तते। एते पदार्थाः परस्परं संसर्गवन्तः आकाङ्क्षादिमत्पदैः स्मारितत्वात् घटमान् एति पदार्थसंसर्गवत् इति। एवञ्च पदहेतुकेन अनुमानेनैव पदार्थसंसर्गरूपज्ञानं जायते इति पदार्थसंसर्गरूपज्ञानं न शाब्दबोधः अपि तु अनुमितिरेव। तादृशीम् अनुमितिं प्रति करणभूतत्वात् शब्दोऽपि अनुमानमेव न तु तस्य पृथक् प्रामाण्यमिष्यते इति वैशेषिकाः मन्यन्ते। तथा च अस्ति वैशेषिकसूत्रमेकम्, एतेन शाब्दमपि व्याख्यातम् इति। किं सूत्रं तत्? एतेन शाब्दमपि व्याख्यातम्। एतेन इत्यस्य अनुमानकरणक अनुमिति प्रदर्शनेन तत्तुल्यत्वात् शाब्दमपि व्याख्यातप्रायमेव तस्य पार्थक्य अनङ्गीकारादिति। एवं रीत्या शब्दार्थयोः तादात्म्यं समव्याप्ततां सम्पाद्य शब्दस्य प्रामाण्यनिरासे हेतुर्भवति। अतः प्रकृतस्य शक्तिप्रकरणस्य शब्दप्रामाण्यसमर्थनस्य च संगतिरपि संगच्छते। प्रिय छात्राः, एवं वैशेषिकेण शब्दप्रामाण्ये तिरस्कृते सति
कथं वैयाकरणैः शब्दः चतुर्थः प्रमाणम् इति अङ्गीकृतम् इति अस्माभिर्दानीं द्रष्टव्यं। तदर्थं किं कर्तव्यं? प्रथमतः वैशेषिकमतनिरासः कार्यः। तत् पश्यामः। एतावत् पर्यन्तं प्रत्यक्षम् अनुमानञ्च द्वे एव प्रमाणे उपमानस्य शब्दस्य च अनुमानान्तर्भावात् इति वैशेषिकमतं परिशीलितं भवद्भिः। शब्दस्य प्रामाण्यं तावत् न केवलं वैयाकरणे स्वीक्रियते अपितु नैयायिका अपि इच्छन्त्येव। तस्मात् प्रथमतः नैयायिकाः कथमेतन्मतं निराकुर्वन्ति इति वीक्ष्य तदनु वैयाकरणानां पक्षम् अवलोकयामः। वैशेषिकैः शब्दस्य प्रामाण्यनिरासे मुख्यतया प्रदर्शितो हेतुः शब्दार्थयोः तादात्म्यं। तादात्म्ये सति शब्दः अर्थं प्रति समव्याप्तः स्यात्, तथा च व्याप्तः शब्दः अर्थमनुमापयति इति। अतः अनुमितिं प्रति जनकत्वात् शब्दोऽपि अनुमानमेव न तु प्रमाणान्तरम् इति वैशेषिकाः अकथयन्। अतो नैयायिकाः अप्रामाण्यापादने हेतुभूतं शब्दार्थयोः तादात्म्यमेव नाङ्गीकुर्वन्ति। एवं सति कुतः समव्याप्यत्वं, कुतो वा अर्थानुमितिजनकत्वं शब्दस्य, अतो न शब्दस्य प्रमाणत्वनिरासः, अतो न शब्दस्य प्रमाणत्वनिरास इति मन्यन्ते नैयायिकाः। कुतः तादात्म्यं नेच्छन्ति इति चेत् तादात्म्यस्य अभेदघटितत्वात् अन्नशब्दोच्चारणे तदभिन्नस्य वस्तुतः अन्नस्यैव मुखे भाव्यमिति मुखे पूर्णता प्रसज्येत। किन्तु लोके तथा अनुभवो नास्ति। अग्निशब्दोच्चारणे तदभिन्नस्य वस्तुतः अनलस्यैव मुखे भाव्यमिति दाहापत्तिः स्यात्। असिशब्दोच्चारणे तदभिन्नस्य वस्तुतः खड्गस्यैव मुखे भाव्यमिति मुखस्य छेदापत्तिश्च स्यात्। अतः शब्दार्थयोः तादात्म्यं नैव सम्बन्धः इति नैयायिकानाम् अभिप्रायः। अमुमेवाभिप्रायं न्यायसूत्रकर्ता स्वकीये सूत्रे स्पष्टयति। तथा चोक्तं न्यायसूत्रकृता गौतममहर्षिणापि पूरण प्रदाह पाटन अनुपलब्धेश्च संबंधाभाव इति। पूरण प्रदाह पाटन अनुपलब्धेश्च संबंधाभाव इति। मुखे अन्नशब्दोच्चारणे पूरणस्य अनुपलब्धेः इत्येवं सूत्रस्य अन्वयः कार्यः। वह्निशब्दोच्चारणे सति प्रदाहस्य अनुपलब्धेः, असिशब्दोच्चारणे सति पाटनस्य च अनुपलब्धेः अदर्शनात्, अनुपलब्धेरित्यस्य अर्थवर्णनम् अदर्शनात् न तादात्म्यं सम्बन्धः इत्येवं रीत्या सूत्रार्थः वर्णनीयो भवति। शब्दार्थयोर्मध्ये तादात्म्यस्य अभावे कः सम्बन्ध इति शङ्का अपि कर्तुं न शक्यते। यतोहि शब्दः आकाशनिष्ठः, अर्थस्तु अन्यत्र विद्यमानः, अर्थज्ञानं तु आत्मनि जायमानम्। एवञ्च शब्दस्य पूर्णतया व्यधिकरणत्वात् अर्थं प्रति व्याप्यत्वाभावाच्च शब्दः न अर्थम् अनुमापयितुं शक्नोति। एवञ्च तादात्म्यस्यैव निरासे तदादाय प्रदर्शिता समव्याप्ततापि नास्ति। समव्याप्ततामादाय शब्दस्य अनुमाने अन्तर्भावशङ्कापि नास्ति। अतः शब्दाज्जायमानं बोधं प्रति करणत्वमादाय शाब्दं प्रति शब्दः प्रमाणम् इत्येव सिद्ध्यति इति नैयायिकानाम् आशयः। इदानीं नैयायिकरीत्या वैशेषिकमतनिरासः कथं भवति इति अस्माभिः दृष्टं। किन्तु नागेशः कथं वैशेषिकमतं निरस्य शब्दप्रामाण्यं व्यवस्थापयति इत्यमुमंशम् इदानीं पश्यामः। शब्दार्थयोः तादात्म्यमादाय शब्दे अर्थव्याप्तता वर्तते,
तस्मात् व्याप्यः शब्दः अर्थानुमितिं जनयतीति शब्दः अर्थानुमितिं प्रति अनुमानविशेष एवेति वैशेषिकमतं शब्दार्थयोः तादात्म्यमेव सम्बन्धो नैव भवितुम् अर्हति तादात्म्यस्य निराकरणद्वारा नैयायिकाः शब्दस्य प्रामाण्यं समर्थयामासुः। एवं रीत्या वैशेषिकमतमपि तिरस्कृतवन्तः। किन्तु नागेशेन तावत् तथा कर्तुं न शक्यते। यतोहि विगतेषु पाठेषु शब्दार्थयोः तादात्म्यं सम्बन्धः स च वस्तुतो अभेदघटितश्चेदपि न दोषः तदेव च तादात्म्यं शक्तिग्राहकम् इति बहुभिः युक्तिभिः साधितवान्। एवञ्च तादात्म्यं सम्बन्धे एव नास्तीति स्वसिद्धान्तस्य हानिं कृत्वा कथं शब्दप्रामाण्यं समर्थयितुं शक्नुयात्। अतो नागेशः शब्दप्रामाण्ये शङ्किते सति अन्याभिः युक्तिभिः शब्दप्रामाण्यं समर्थयितुं यतते। कथमनेन वैशेषिकमतनिरासः क्रियते इति इदानीं पश्यामः। शब्दार्थयोः तादात्म्ये सति शब्दः अर्थव्याप्यः इति व्याप्यशब्दः अर्थानुमितिं जनयतीति वैशेषिकानाम् अभिप्रायः आसीत्। किन्तु शब्दः अर्थं प्रति व्याप्यश्चेत् तावन्मात्रेण अर्थानुमितिं न जनयति। यथा धूमः वह्निव्याप्यश्चेत् तावन्मात्रेण वह्न्यनुमितिं जनयित्वा धूमोनुमानम् इति संज्ञां न लभते। अपि तु अस्ति तत्र कश्चन प्रक्रियाविशेषः। तथा हि अनुमितौ व्याप्तिज्ञानस्य करणतया करणस्य च व्यापारावश्यं भावित्वात् व्याप्तिज्ञानं प्रति परामर्शरूपव्यापारः स्वीक्रियते। दृश्यते च एषा व्यवस्था सर्वत्र अनुमानेषु। तथा हि वह्निमान् धूमात् इत्यत्र वह्निव्याप्यो धूमः इति व्याप्तिज्ञान अनन्तरं परामर्शः व्यापारः स्वीक्रियते। परामर्शश्च व्याप्तिविशिष्टपक्षधर्मतारूपः। यथा वह्निव्याप्य धूमवान् पर्वतः इति परामर्शो व्यापारो जायते। तदनन्तरं हि वह्निमान् पर्वत इत्यनुमितिर्जायते। ततश्च अनुमितिकरणत्वात् धूमोऽनुमानम् इति वा व्याप्तिज्ञानमनुमानमिति वा संज्ञां लभते। प्रकृते तथा नास्ति। अर्थव्याप्यं पदम् इति व्याप्तिज्ञान अनन्तरम् अर्थव्याप्यपदवानयम् इति परामर्शो जायते। तदनुशाब्दबोध इति नास्ति प्रक्रिया। अर्थव्याप्यं पदम् इति व्याप्तिज्ञानसमनन्तरमेव पक्षधर्मता अनपेक्षतया परामर्शादिकं विनैव शाब्दबोधो जायमानो अनुभवसिद्धः। अतः शब्दाज्जायमानं ज्ञानं न अनुमितौ अन्तर्भवति नापि शब्दः अनुमाने प्रमाणे अन्तर्भवति। अतः शब्दस्य पृथक् प्रमाणत्वं स्वीकर्तव्यमेव। अपि च अनुमितिस्थले पर्वतो वह्निमान् इति सिद्धिसत्त्वे वह्न्यनुमितिर्मे जायताम् इति सिषाध ईशां विना अनुमितिर्नैव भवति इति सिद्धान्तः। अनुभवसिद्धश्चायं विषयः। यदि शब्दाज्जायमानो बोधोऽपि अनुमितावन्तर्भूतः स्यात् तदा सोऽपि बोधः निश्चयसत्त्वे सिषाध ईशां विना नैव उत्पाद्यः। किन्तु घटवद्भूतलम् इति निश्चये सत्यपि घटवद्भूतलमिति वाक्यं श्रुतवतां शाब्दबोधो जायमानः अनुभवसिद्धः वर्तते। अतः बोधोऽयं शब्दाज्जायमानः न अनुमितौ अन्तर्भवति अपि तु तादृशबोधं प्रति करणीभूतः शब्दोऽपि न अनुमाने अन्तर्भवति। अतः शब्दस्य पृथक् प्रामाण्यं स्वीकर्तव्यमेवेति नागेशोक्तः परिहारः। एवं नागेशेन वैशेषिकमतं निरस्य पुनः शब्दस्य प्रामाण्ये युक्त्यन्तराण्यपि प्रदर्श्यन्ते। शब्दप्रामाण्यं नैयायिकाः
तादात्म्यं तिरस्कृत्य साधितवन्तः। नागेशस्तु प्रकारान्तरेण शब्दप्रामाण्यं व्यवस्थापितवान्। तथा सत्यपि अन्या अपि युक्तयो नागेशेन प्रदर्शिताः। ताः अत्र पश्यामः। यदि शब्दः अनुमानमेव न तु पृथक् प्रमाणं तर्हि व्याप्तिज्ञानसापेक्षतयैव सर्वदा अर्थोपस्थितिं जनयेत्। किन्तु तथा अनुभवो नास्ति। व्याप्तिस्मृतिमन्तरेणापि पदात् पदार्थप्रत्ययस्य अनुभवसिद्धत्वमस्ति। अपि च शब्दात् बोधे जाते तदनन्तरं शाब्दयामि इति अनुव्यवसायः अनुभवसिद्धोऽस्ति। प्रत्येकज्ञान अनन्तरं ज्ञानविशिष्टविषयकं ज्ञानम् अनुव्यवसायात्मकं जायते। यथा घटदर्शन अनन्तरं घटं चाक्षुषयामि इति अनुव्यवसायः, वह्न्यनुमित्यनन्तरं वह्निमनुमिनोमि इत्यनुव्यवसायश्च प्रसिद्धः। तद्वत् घटपदश्रवणानन्तरं घटविषयके बोधे जाते सति तदनुजायमानः अनुव्यवसायः घटं शाब्दयामीत्येव वर्तते, न तु घटमनुमिनोमीति। यदि शब्दस्य अनुमाने अन्तर्भावः तदा शब्दाज्जायमानस्य बोधस्य अनुमितौ अन्तर्भावः स्यात्। तदा घटविषयके बोधे जाते सति घटमनुमिनोमीत्येव अनुव्यवसायः स्यात्। तस्मात् शब्दस्य न अनुमानान्तर्भावः पृथक् प्रामाण्यमेव अङ्गीकर्तव्यम्। शब्दज्ञानस्य यथाकथञ्चित् अनुमितित्वस्वीकारेपि, शब्दज्ञानस्य नाम शब्दजन्यशाब्दात्मकज्ञानस्य यथाकथञ्चित् अनुमितित्वस्वीकारेपि शब्दस्य प्रामाण्यकल्पनम् अपरिहार्यमेव। तथा हि यदि शब्दस्य अनुमाने अन्तर्भावात् तज्जन्यज्ञानस्य अनुमितित्वेपि शाब्दयामीत्यनुव्यवसायबलात् शाब्दत्वमिति जातिः तस्मिन् ज्ञाने कल्पनीया। एवञ्च अनुमितिविशेषे वर्तमाना जातिः शाब्दत्वजातिः इति फलति। तथा सति शाब्दत्वरूप अनुमितित्व व्याप्य धर्मावच्छिन्नं प्रति आकाङ्क्षादिज्ञानस्य कारणतया आवश्यकतया पुनस्तत्र कार्ये अनुमितित्वरूप धर्मकल्पनस्य तदर्थं व्याप्तिस्मृत्यादेश्च कारणत्वकल्पनं व्यर्थमेव गौरवावहञ्च स्यात्। अपि च पर्वतो वह्निमान् इति सिद्धिसत्त्वे अनुमितिर्नैव उत्पद्यते इत्यनुभवसिद्धोऽयं विषयः। तदनुरोधेन अनुमितिनिष्ठप्रतिबध्यतानिरूपितप्रतिबन्धकतावती सिद्धिः इति कश्चन प्रतिबध्यप्रतिबन्धकभावः कल्पितश्च। घटवद्भूतलम् इति निश्चये सत्यपि घटवद्भूतलमिति शब्दात् शाब्दबोधस्तु जायमानो दृश्यते। यदि शब्दाज्जायमानस्यापि ज्ञानस्य अनुमितित्वं स्यात्, शब्दस्यापि अनुमानत्वं च स्यात्, तदा उक्तस्थले पूर्वोक्तप्रतिबध्यप्रतिबन्धकभावस्य विभिचारः स्यात्। अतः तत्र प्रतिबध्यप्रतिबन्धकभावे शाब्दातिरिक्तानुमितिनिष्ठप्रतिबध्यतानिरूपितप्रतिबन्धकतावती सिद्धिः इति प्रतिबध्यप्रतिबन्धकभावस्य सङ्कोचः कल्पनीयः स्यात्। तथा च सिद्धे प्रतिबध्यप्रतिबन्धकभावे शाब्दातिरिक्तेति विशेषणं देयमिति गौरवञ्च स्यात्। अस्मन्मते तु शब्दस्य अनुमानत्वमेव नास्ति, तज्जन्यज्ञानस्य अनुमितित्वमपि नास्ति इति पूर्वोक्तप्रतिबध्यप्रतिबन्धकभावस्य तत्र प्रसङ्ग एव नास्ति चेत् कुतस्तस्य विभिचारः? अतोपि हेतोः शब्दस्य पृथक् प्रामाण्यं स्वीकर्तव्यं स्यात् इति युक्त्यन्तराणि प्रदर्शयति नागेशः। अत्र काचन शङ्का स्यात्। यदि घटवद्भूतलम् इति निश्चयसत्त्वेपि घटवद्भूतलम् इति शब्दजन्यबोधो अनुभवसिद्धः, तदा तावन्मात्रेण प्रतिबध्यप्रतिबन्धकभावस्य न व्यभिचारः, नापि तत्परिहाराय सङ्कोचः कार्यः। किन्तु घटवद्भूतलम् इति निश्चयस्य द्विक्षणावस्थायित्वेन तन्नाश अनन्तरमेव जातोऽयं बोध इति स्वीक्रियते। अतः
तस्य बोधस्य अनुमितित्वस्वीकारेऽपि न क्षतिः नापि शब्दस्य अनुमानत्वस्वीकारे क्षतिर्वर्तते इति चेत् अनुभवविरोधः स्यात्। घटवद्भूतलम् इति निश्चयसत्त्वदशायामेव घटवद्भूतलम् इति शब्दात् प्रत्ययो दृश्यते, न तु तन्नाश अनन्तरम्। अतः पूर्वोक्तदोषस्तदवस्थ एव स्यात्। ननु क्षणद्वयस्य अत्यन्तं सूक्ष्मत्वात् न अनुभवविरोध इति चेत् तर्हि शाब्दानुमितिस्थले इव सर्वत्र तथैव प्रसङ्गः। वह्निमान् पर्वतः इत्याद्यनुमितिस्थलेऽपि सिद्धिनाश अनन्तरमेव अनुमितिस्वीकारेणैव उपपत्तौ सिद्धेः प्रतिबन्धकत्वकल्पनेव व्यर्थमिति सिद्धान्तभङ्गः स्यात्। अपि च यत्र वह्निव्याप्य धूमवान् पर्वतो वह्निमान् इति चाक्षुषनिश्चयः वर्तते ततः सिषाधईषा तत्र अनुमितिर्जायते एव। सिषाधईषा विरह विशिष्ट सिद्ध्यभावः पक्षतेति पक्षता लक्षणे सिषाधईषेति विशेषणं संगच्छते। यदि सिद्धिनाशानन्तरमेव अनुमितिः तदा सिषाधईषाकालेऽपि इष्टानुमितिर्न स्यादिति महदनिष्टमापद्येत। अतः उक्तरीत्या कल्पना नैव कर्तुं शक्यते। शब्दस्य पृथक् प्रामाण्यं स्वीकर्तव्यमेव, न तस्य अनुमाने अन्तर्भावः सम्भवति। प्रिय छात्राः, एतावता अद्यतनपाठः समाप्तिं गच्छति। समापनात् प्राक् सिंहावलोकन्यायेन सारम् एकवारं पश्यामः। शब्दार्थयोः तादात्म्यस्वीकारे अभेदे पर्यवसानात् शब्दः अर्थं प्रति व्याप्यो भवतीति यथा धूमः व्याप्यः व्यापकीभूतस्य वह्नेः अनुमितिं जनयति तथा व्याप्यः शब्दः अर्थानुमितिमेव जनयति, न तु शाब्दमिति शब्दस्य अनुमाने एव अन्तर्भाव इति वैशेषिकस्य आशंका। अतः शब्दार्थयोः तादात्म्यमेव नैव स्वीकर्तव्यम्। तथा सति अशिशब्दोच्चारणे मुखे दाहापत्तिः स्यात्। अतः तादात्म्यमेव नास्तीति न शब्दस्य अनुमाने अन्तर्भावप्रसङ्ग इति नैयायिकाः अवोचन्। किन्तु नागेशेन यतः शब्दार्थयोः तादात्म्यमस्तीति बहुधा निरूपितम्, अतः तादात्म्यमङ्गीकृत्यापि समाधानमुक्तम्। अनुमितिर्नाम पक्षधर्मता परामर्शञ्च अपेक्ष्य जायमानं ज्ञानम्। शब्दाज्जायमानस्तु पक्षधर्मताभ्यनपेक्षितैव जायमानो दृश्यते, अतः तस्य अनुमितित्वं नैव सम्भवति। अनुमितित्वासम्भवे तत्कारणीभूतस्य शब्दस्यापि अनुमानत्वं नैव सिद्ध्यति। एवं यदि शब्दोनुमानविशेषः तदा सिद्धिसत्त्वे अनुमितेरदर्शनात् अनुमितिं प्रति प्रतिबन्धिका सिद्धिरिति प्रतिबन्ध्यप्रतिबन्धकभावो वर्तते। तत्र शाब्दातिरिक्तेति विशेषणञ्च प्रक्षेप्यमिति गौरवञ्च स्यादिति बहुभिः दूषणैः शब्दस्य न अनुमानत्वमिति व्यवस्थापितवान् नागेशः। एतावता अयं पाठः समाप्तिं गच्छति। नमस्काराः।